श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवान् उवाच ऊर्ध्वमूलं मदशाखम् अस्वस्थं प्राहुरव्ययं छन्नासि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसृतासि शाखा गुणः प्रबुद्धा विषयप्रवाला अश्वस्थमूला नरुसान्दतानि कर्माणुबन्धीनि मनुष्यलोके न रूपमस्येततोपलभ्यन्ते नान्तो न चान्दी च शतं प्रजेष्ट अस्वस्थमेनं सुविरूपमूलगस्तप्रशस्त्रे दृढेन छित्त्वा ततः पदं परिमार्गितव्य यस्मै गता न निवर्तन्ति भूर्य तमेव चात्य पुरुषो प्रपद्ये यस्तः प्रवृत्ति प्रसृता पुराणी निर्माणमोहजितसङ्गदोषा अध्यात्मनित्य विनिवृत्तकामा त्रद्रे विमुक्ता सुखदुःखसङ्ख्ये यस्तः प्रमूढा पदमव्ययं न तदाशयते सूर्यो न शशाङ्को न पावकः यत्तद्वा न निवर्तन्ते यद्वामपरमं मम ममेवाशो जीवल्लोके जीवभूतसनातना मनःशस्त्राणि दीर्याणि प्रकृतिस्थानि कस्यति शरीर यद्वानोति यच्चाप्युत्क्रामति षडा गृहीत्वेतानि संयासि वायुगृद्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्खितं वापि भुजनं वा गुणानि तं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः